भक्तामरप्रणतिमौलिमणे प्रभाणा मुद्योतिकन्दलिति पापितमो वितानम् सम्यक् प्रणम्य जिनिपादयुगन् युगादा वालम्बनं भवजले पतितान् जनानाम्। यः संस्तुतः सकलिवाङ्मयतत्त्वबोधा दुद्भूतिबुद्धिपटुभिः सुरलोकनाथैः स्तोत्रैर्जगत्रितयचित्तहरैरुदारैः स्तोष्ये किलाहमपि तं प्रतिमं जिनेन्द्रम्। बुद्ध्या विनापि विबुधार्चितपादपीठ स्तोतुं समुद्यति मतिर्विगतत्रपोऽहम्। बालं विहाय जलसंस्थितमिन्दुबिम्ब मन्यः क इच्छति जनः सहसा गृहीतुम्। वक्तुं गुणान् गुणसमुद्रशशाङ्किकान्तान् कस्ते क्षमः सुरगुरुप्रतिमोऽपि बुद्ध्या कल्पान्ते काले पवनोत्थति नक्रचक्रं को वा तरितुमलिमम्बुनिधिं भुजाभ्याम्। सोऽहं तथापि तव भक्तिवशान् मुनीश कर्तुं विगतशक्तिरपि प्रवृत्तः। प्रीत्यात्मवीर्यमविचारि मृगी मृगेन्द्रं नाभेति किं निजशिशोः परिपालनार्थम्। अल्पश्रुतं श्रुतिवतां परिहास्यधाम त्वद्भक्तिरेव मुखरीकुरुते वलान्मां। यत्कोकिलः किल मधौ मधुरं विरौति तच्चामृचारुकलिकानिकरैकहेतु। त्वत्संस्तवेन भवसन्ततिसन्निबद्धं पापं क्षणाच्छयमुपैति शरीरभाजा। आक्रान्ते लोकमलिनीलिमशेषमाशो सूर्यांशुभिन्नमिव शार्वरिमन्धकारम्। मत्वेति नाथ तव संस्तवनं मयेद मारभ्यते तनुधियापि तव प्रभावात्। चेतो हरिष्यति सतां नलिनीदलेषु मुक्ता फलद्युतिमुपैति ननोद्बिन्दुः। आस्तान्तवस्तवनिमस्ति समस्ति दोषं त्वत्सङ्कथापि जगतां दुरितानि हन्ति। दूरे सहस्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्जी। नात्यद्भुतं भुवनभूषणभूतनाथ भूतैर्गुणैर्भुवि भवन्ति मवेष्टुवन्तः। तुल्या भवन्ति भवतो ननु तेन किं वा भूत्याश्रितं य इह नात्मसमं करोति। दृष्ट्वा भवन्ति मनिमेष विलोकिनीयं नान्यत्र तोष्यमुपयाति जनस्य चक्षु। पीत्वा पयः शशिकरद्युतिदुग्धसिन्धो चारञ्जलञ्जलिनिधेरसितुं क इच्छेत्। यहि शान्तिरागिरुचिभिः परमाणुभिस्त्वं निर्मापितस्त्रिभुवनैकललामिभूत। तावन्तेव खलु तेऽप्यण्वः पृथिव्या यत्ते समानमपिरन्नहि रूपमस्ति। वक्त्रं क्वते सुरनरो रगिनेत्रहारी निःशेष निर्जित जगत्त्रितयोपमानम्। बिम्बं कलङ्के मलिनं क्व निशाकरस्य यद्वासरे भवति पाण्डुपलाशकल्पम्। सम्पूर्णमण्डलशशाङ्किकलाकलाप शुभ्रा गुणास्त्रिभुवनं तौलङ्घयन्ति। ये संसृताश्रीजगदीश्वरनाथमेकं कस्तान् निवारयति सञ्चरितो यथेष्टम्। चित्रं किमत्र यदि ते त्रिदशाङ्गिनाभिर्नीतं मनागपि मनो न विकारमार्गम्। कल्पान्त्यकाले मरुता चलिताचलेन किं मन्दिराद्रिशिखिरञ्चलितं कदाचित्। निर्धूमवर्तिरपवर्जिततैलपूरः कृत्स्नं जगत्त्रयमिदं प्रकटीकरोषि। गम्यो न जातु मरुताञ्चलिताचलानां दीपो परस्त्वमशिनाथ जगत्प्रकाशः। नास्तन् कदाचिदुपयासि न राहुगम्यः स्पष्टीकरोषि सहसा युगपज्जगन्ति। नाम्भोधरोदरनिरुद्धमहाप्रभावः सूर्यातिशायि महिमासि मुनीन्द्रलोके। नित्योदयन्दलितमोहे महान्धकारं गम्यन्न राहुवदनस्य न वारिदानां। विभ्राजते तौ मुखाब्जमनल्पकान्ति विद्योतयज्जगदपूर्वशशाङ्किबिम्बम्। किं शर्वरीषु शशिनाहनि विवस्वता वा युष्मन्मुखेन्दुदलितेषु तमासुनाथ। निष्पन्नशालिवनशालिनि जीवलोके कार्यं कियज्जलधरैर्जलभारिनम्रैः। जानन् यथा त्वयि विभाति कृतावकाशं नैवं तथा हरिहरादिषु नायकेषु। तेजोस्फुरन्मणिषु याति यथा महत्त्वं नैवं तु काचित् शकले किरणाकुलेऽपि। मन्ये वरन् हरिहरादये विदृष्टा दृष्टेषु येषु हृदयं त्वयि तोषिमेति। किं वीक्षितेन भवता भुवि येन नान्यः कश्चिन्मनोहरति नाथ भवान्तरेऽपि। स्त्रीणां शतानि शतशो जनयन्ति पुत्रान् नान्यासुतं तदुपमं जननी प्रसूता। सर्वादिशो दधति भानि सहस्ररश्मिं प्राच्येव दिग्जनयति स्फुरदंशुजालं। त्वामामनन्ति मुनयः परमं पुमांश मादित्यवर्णममिलन्तमसः पुरस्तात्। त्वामेव सम्यगुपलभ्य जयन्ति मृत्युं नान्यः शिवः शिवपदस्य मुनीन्द्रपन्था। त्वामव्ययं विभुमचिन्त्यमसङ्ख्यमाद्यं ब्रह्माणिमीश्वरिमनन्त्यमनङ्गकेतुं। योगीश्वरं विदितयोगिमनेकमेकं ज्ञानस्वरूपममिलं प्रवदन्ति सन्तः। बुद्धस्त्वमेव विबुधार्चितबुद्धिबोधात् त्वं शङ्करोषि भुवनत्रयशङ्करत्वात्। दातासि धीरशिवमार्गविधेर्विधानात् व्यक्तं त्वमेव भगवन् पुरुषोत्तमोऽसि। तुभ्यं नमस्त्रिभुवननाथ। त्रिभुवनार्तिहराय नाथ तुभ्यं नमः क्षितितलामलिभूषणाय तुभ्यं नमस्त्रिजगतः परमेश्वराय तुभ्यं नमो जिनभवोदधिशोषणाय। को विस्मयोऽत्र यदि नामि गुणैरशेषैस्त्वं संश्रितो निरविकाशितया मुनीश दोषैरुपात्तविविधाश्रयजातगर्वैः स्वप्नान्तरेऽपि न कदाचिदपेक्षितोषि। उच्चैरशोकितरुसंसृतमुन्मयूख मा भाति रूपममिलं भवतो नितान्तं स्पष्टोल्लसत्किरणमस्तितमो वितानं बिम्बन् रवेरिव पयोधरपार्श्ववर्ती। सिंहासने मणिमयूखशिखा विचित्रे विभ्राजते तौ वपुः कनिकावदातं बिम्बं वियद्विलसिदंशुलतावितानं तुङ्गोदयादृशिरसीव सहस्ररश्मिः। कुन्दावदात् चलचामरचारुशोभं विभ्राजते तौ वपुः कलिधौतिकान्तं उद्यशशाङ्कशुचिनिर्झरिवारिधार मुच्चैस्तटन् सुरगिरेर्विषातिकम्भं छत्रत्रयन्तौ विभाति शशाङ्किकान्त मुच्चैः स्थितं स्थगितभानुकरप्रतापं मुक्ताफलप्रकरजालिविवृद्धिशोभं प्रख्यापयत्रिजगतः परमेश्वरत्वं। गम्भीरतारिरौ पूरितदिग्विभागस्त्रैलोक्ये लोके शुभसङ्गमविभूतिदक्षः सद्धर्मे राजजय घोषण घोषिकः सन् खेदुन्दुभिर्ध्वनति ते यशसः प्रवादी। मन्दारसुन्दरि नमेरुसुपारिजात सन्तानिकादिकुसुमोत्करिवृष्टिरुद्घा गन्धोदिविन्दुशुभमन्दिमरुत्प्रपाता दिव्या दिवः पतति ते वचसान्ततिर्वा। शुम्भत्प्रभावलय भूरि विभा विभोस्ते लोकत्रये द्युतिमतान् द्युतिमाक्षिपन्ति प्रोद्यद्दिवाकर निरन्तरि भूरि संख्या दीप्त्या जयत्यपि निशामपि सौम्य सौम्या। स्वर्गापवर्गगमि मार्गि विमार्गणिष्ठः सद्धर्मितत्त्वकथिनैकपटुस्त्रिलोक्याः दिव्यत्वनिर्भवति ते विशदार्थ सर्व भाषा स्वभावपरिणामि गुणैः प्रयोज्यः। उन्निद्रहेमिनौ पङ्कजपुञ्जकान्ति पर्युल्लसन्नखिमयूखिशिखाभिरामौ पादौ पदानि तौ यत्र जिनेन्द्र दत्तः पद्मानि तत्र विबुधाः परिकल्पयन्ति। इत्थं यथा तौ विभूतिरभूज्जिनेन्द्र धर्मोपदेशनिविधौ न तथा परस्य यादृक्प्रभादिनिकृतः प्रहतान्धिकारा तादृक्कुतो ग्रहगणस्य विकासिनोऽपि। श्रोतन्मदाविलविलोलिकपोलिमूल मतभ्रमद्भ्रमरिनादिविवृद्धिकोपम् ऐरावताविमिभिमुद् पतन्तम् दृष्ट्वा भयं भवति नो भवदाश्रितानां। भिन्नेव कुम्भगलिदुज्ज्वलिशोणिताक्ता मुक्ताफलप्रकरभूषितभूमिभागः बद्धक्रमः क्रमे गतन् हरिणाधिपोऽपि नाक्रामति क्रमयुगाचलसंसृतन्ते। कल्पान्ते काले पविनोत्तत् वहनिकल्पं दावानलञ्ज्वलितमुज्ज्वलमोत्स्फुलिङ्गम् विश्वञ्जिघत्सुमिव सम्मुखमापतन्तं त्वन्नामि कीर्तने जलं शमयत्यशेषम्। रक्तिक्षणं समधिकोकिलकण्ठनीलं क्रोधोत्थतं फणिर्मुत्फणिमापतन्तम् आक्रामति क्रमे युगैर्निरस्तिशङ्कस्त्वन्नामिनागिदमनि हृदयस्य पुंसः। वल्गत्तुरङ्गि गजगर्जित भीमनाद माजौवलं बलवतामपि भूपतीना उद्यद्दिवाकरिमयूखशिखापविद्धं त्वत्कीर्तनात्तमेवाशु वेदामुपैति। कुन्ताग्रभिन्नगजशोणितवारिवाह वेगावतारितरुणातुर्योध भीमे युद्धे जयं विजित दुर्जय जेय पक्षास् त्वत्पादिपङ्कजीवनाशयिणो लभन्ते। अम्भोनिधौ क्षुभित भीषण नक्रचक्र पाठीन पीठ भयदोल्बडवाड्वाग्नौ रङ्गत्तरङ्ग शिखरस्थित यानि पात्रास् त्राशं विहाय भवतः स्मरणाद् व्रजन्ति। उद्भूत भीषण जलोदरि भारिभोग्नाः शोच्यान् दशामुपगताश्च्युतजीविताशाः त्वत्पादिपङ्कजरजोमृतदिग्धदेहा मर्त्या भवन्ति मकरध्वजतुल्यरूपाः। आपादिकण्ठमुरुशङ्खलिवेष्टिताङ्गा गाढं बृहन्निगडकोटिनिकृष्टजङ्घा त्वन्नामे मन्त्रिमनिशं मनुजाः स्मरन्तः सद्यः स्वयं विगतिवन्धिभया भवन्ति। मत्तद्विपेन्द्रमृगराजिदवानिलाहि सङ्ग्रामे वारिधि महोदरबन्धिनोत्थम् तस्याशु नाश्यमुपयाति भयं वियेव यस्तावकंस्तौमिमं मतिमानिधीते। स्तोत्रसृजन्तौ जिनेन्द्रगुणैर्निबद्धां भक्त्या मया विविधवर्णविचित्रपुष्पां दत्ते जनो यैः कण्ठे गतामजस्रं तं मानितुङ्गिमवशासमुपैति लक्ष्मी तं मानितुङ्गिमवशासमुपैति लक्ष्मी तं मानितुङ्गिमवशासमुपैति लक्ष्मी। इति श्रीभक्तामरस्तोत्रम्।